अष्टाङ्गहृदयसंहिता सूत्रस्थानं पञ्चदशोऽध्यायः। शोधनादिगणसंग्रहम्। अथातः शोधनादिगणसंग्रहमध्यायं व्याख्यास्यामः इति स्माहुरात्रेयादयो महर्षयः। मदनमधुकलम्बा निम्बबिम्बिविशाला त्रपुसकुटजमूर्वा देवदालीकृमिघ्नम् विदुलदहनचित्राः कोशवत्यौ करैजः कणलवणवचैला सर्षपाश्छर्दनानि निकुम्भकुम्भत्रिफला गवाक्षी स्नुक्शङ्खिनी नीलिनितिल्वकानि शम्याककम्पिल्लकहेमदुग्धा दुग्धैः च मूत्रैः च विरेचनानि मदनकुटजकुष्ठदेवदाली मधुकवचा दशमूलदारुरास्नाः यवमिषिकृतवेधनङ्कुलत्था मधुलवणं त्रिवृता वेल्लापामार्गव्योषदार्वीसुराला बीजं शैरीशं बार्हतं शैग्रवै च सारो माधूकः सैन्धवन्तार्क्ष्यशैलं त्रुट्यौ पृथ्वीका शोधयन्त्युत्तमाङ्गम् भद्रदारुनतं कुष्ठं दशमूलं बलाद्वयं वायुं वीरतरादिश्च विदार्यादिश्च नाशयेत् दूर्वानन्ता निम्बवासात्मगुप्ता गुन्द्राभीरुः शीतपाकी प्रियङ्गुः न्यग्रोधादिः पद्मकादिः स्थिरे द्वे पद्मौ वन्यं सारिवादिश्च पित्तम् आरग्वधादिरर्कादिर्मुष्ककाद्योऽसनादिकः सुरसादिः समुस्तादिर्वत्सकादिर्बलासजित् जीवन्ती काकोल्यौ मेदे द्वे मुद्गमाशपर्ण्यौ च वृषभकजीवकमधुकै चेति गणो जीवनीयाख्यः विदारिपैचाङ्गुलवृश्चिकाली वृश्चीव देवाह्वयशूर्पपर्ण्यः कण्डूकरी जीवनरस्वसंज्ञे द्वे पैचके गोपसुता त्रिपादी विदार्यादिरयं हृद्यो बृहणो वातपित्तः शोषगुल्माङ्गमर्दोर्ध्वश्वासकासहरो गणः सारिवोशीरकाश्मर्य मधुकशिशिरद्वयं यष्टिपरूषकं हन्ति दाहपित्तास्रतृज्वरान् पद्मकपुण्ड्रौ वृद्धितुगर्ध्यः शृङ्ग्यमृता दशजीवनसंज्ञाः स्तन्यकराघ्नन्तीरणपित्तं प्रीणनजीवनबृहणवृष्याः परूषकं वराद्राक्षा कट्फलं कतकात्फलं राजाह्वन् दाडिमं शाकं तृण्मूत्रामयवातजित् ऐजनं फलिनीमांसी पद्मोत्पलरसाञ्जनं शैलामधुकनागाह्वं विषान्तर्दाहपित्तनुत् पटोलकटुरोहिणीचन्दनं मधुस्रवगुडूचिपाठान्वितं निहन्ति कफपित्तकुष्ठज्वरान् विषं वमिमरोचकं कामलाम् गुडूची पद्मकारिष्टधानकारक्तचन्दनं पित्तश्लेष्मज्वरच्छर्दि दाहतृष्णाघ्नमग्निकृत् आरग्वधेन्द्रयवपाटलिकाकतिक्ता निम्बामृता मधुरसाश्रुववृक्षपाठाः भूनिम्बसैर्यकपटोलकरैजयुग्म सप्तच्छदाग्निसुषवीफलबाणघोण्टाः आरग्वधादिर्जयति छर्दिकुष्ठविषज्वरान् कफं कण्डूं प्रमेहै च दुष्टव्रणविशोधनः असनतिनिशभूर्ज श्वेतवाहप्रकीर्याः खदिरकदरभण्डीशीशपामेषशृङ्ग्यः त्रिहिमतलपलाशा जोङ्गकः शाकशालौ क्रमुकधवकलिङ्गच्छागकर्णाश्वकर्णाः असनादिर्विजयते श्वित्रकुष्ठकफक्रिमीन् पाण्डुरोगं प्रमेहै च मेदो दोषनिबर्हणः वरुणसैर्यकयुग्मशतावरी दहनमोरटबिल्वविषाणिकाः द्विबृहती द्विकरैजज्जयाद्वयं बहलपल्लवदर्भरुजाकराः
वरुणादिः कफं मेदो मन्दाग्नित्वन्नियच्छति आढ्यवातं शिरःशूलं गुल्मै चान्तः सविद्रधिम् ऊषकस्तुत्थकं हिङ्गु कासीसद्वयसैन्धवं सशिलाजतु कृच्छ्राश्मगुल्ममेदः कफापहम् वेल्लन्तरारणिकबूकवृषाश्मभेद गोकण्टकेत्कटसहाचरबाणकाशाः वृक्षादनीनलकुशद्वयगुण्ठगुन्द्रा भल्लूकमोरटकुरण्टकरम्भपार्थाः वर्गो वीरतराद्योऽयं हन्ति वातकृतान् गदान् अश्मरीशर्करामूत्रकृच्छ्राघातरुजाहरः रौद्रशाबरकरौद्रपलाशा जिङ्गिणीसरलकट्फलयुक्ताः कुत्सिताम्बकदलीगतशोकाः शैलवालुपरिपेलवमोचाः एष रौद्रादिको नाम मेदः कफहरो गणः योनिदोषहरः स्तम्भी वर्ण्यो विषविनाशनः अर्कालर्कौ नागदन्ती विशल्या भार्ङ्गीरास्ना वृश्चिकाली प्रकीर्या प्रत्यक्पुष्पी पीततैलोदकीर्या श्वेतायुग्मन्तापसानाय च वृक्षः अयमर्कादिको वर्गः कफमेदो विशापहः कृमिकुष्ठप्रशमनो विशेषाद्व्रणशोधनः सुरसयुगफणिज्यं कालमालाविडङ्गं खरबुसवृषकर्णी कट्फलङ्कासमर्दः क्षवकसरसिभार्ङ्गी कार्मुकाः काकमाची कुलहलविषमुष्टी भूस्तृणो भूतकेशी सुरसादिर्गणः श्लेष्म मेदः कृमिनिषूदनः प्रतिश्यायारुचिश्वास कासघ्नो व्रणशोधनः मुष्ककस्नुग्वराद्वीपी पलाशधवशिंशपाः गुल्ममेहाश्मरीपाण्डु मेदोर्षः कफशुक्रजित् वत्सकमूर्वाभार्ङ्गी कटुकामरीचङ्घुणप्रिया च गण्डीरम् एलापाठा जाजी कट्वङ्गफलाजमोदसिद्धार्थवचाः जीरकहिङ्गुविडङ्गं पशुगन्धापैचकोलकं हन्ति चलकफमेदः पीनस गुल्मज्वरशूलदुर्नाम्नः वचाजलददेवाह्व नागरातिविषाभयाः हरिद्राद्वययष्ट्याह्व कलशीकुटजोद्भवाः वचाहरिद्रादिगणा वामातिसारनाशनौ मेदः कफाढ्यपवनस्तन्यदोषनिबर्हणौ प्रियङ्गुपुष्पाञ्जनयुग्मपद्माः पद्माद्रजो योजनवल्यनन्ता मानद्रुमो मोचरसः समङ्गा पुन्नागशीतं मदनीयहेतुः अम्बष्ठामधुकन्नमस्करी नन्दीवृक्षपलाशकच्छुराः रौद्रन्धातकी बिल्वपेशिके कट्वङ्गः कमलोद्भवं रजः गणौ प्रियङ्गम्बष्ठादि पक्वातिसारनाशनौ सन्धानीयौ हितौ पित्ते व्रणानामपि रोपणौ मुस्तावचाग्निद्विनिषाद्वितिक्ता भल्लातपाठा त्रिफला विशाख्याः कुष्ठन्त्रुटी हैमवती च योनिस्तन्यामयघ्नामलपाचनाश्च न्यग्रोधपिप्पलसदाफलरौद्रयुग्मै जम्बूद्वयार्जुनकपीतनसोमवल्काः प्लक्षाम्रवैजुलपियालपलाशनन्दी कोलीकदम्बविरला मधुकं मधुकम् न्यग्रोधादिर्गणो व्रण्यः सङ्ग्राही भग्नसाधनः मेदः पित्तास्रतृड्दाह योनिरोगनिबर्हणः एलायुग्मतुरुष्ककुष्ठफलिनी मांसी जलध्यामकं पृक्काचोरकचोचपत्रतगरस्थौणेयजातिरसाः शुक्तिर्व्याघ्रनखोमराह्वमगुरुः श्रीवासकः कुङ्कुमं चण्डागुग्गुलुदेवधूपखपुराः पुन्नागनागाह्वयम् एलादिको वातकफौ विषञ् च विनियच्छति वर्णप्रसादनः कण्डूपिटिकाकोठनाशनः
श्यामादन्ती द्रवन्ती क्रमुककुटर्णा शङ्खिनी चर्मसाह्वा स्वर्णक्षीरी गवाक्षी शिखरिरजनकच्छिन्नरोहा करैजाः बस्तान्त्री व्याधिघातो बहलबहुरसस्तीक्ष्णवृक्षात् फलानि श्यामाद्यो हन्ति गुल्मं विषमरुचिकफौ हृद्रुजं मूत्रकृच्छ्रम् त्रयस्त्रिंशदिति प्रोक्ता वर्गास्तेषु त्वलाभतः युञ्जात्तद्विधमन्यच्च द्रव्यै जह्यादयौगिकम् एते वर्गा दोषदूष्याद्यपेक्ष्य कल्कक्वाथस्नेहलेहादियुक्ताः पानेनस्येन्वासनेन्तर्बहिर्वा लेपाभ्यङ्गैर्घ्नन्ति रोगान् सुकृच्छ्रान् इति श्रीवैद्यपतिसिंहगुप्तसूनु श्रीमद्वाग्भटविरचितायाम् अष्टाङ्गहृदयसंहितायां सूत्रस्थाने शोधनादिगणसंग्रहो नाम 15 अध्यायः।